व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयात् कनकमहिमा मानसे वागधीशा। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपुटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपुटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्य महाभाष्यव्याख्याने। चुटु इति सूत्रस्य व्याख्यानं चलति। पूर्वदिने ही चर्चा एतस्मिन् सूत्रे सञ्जाता। अधुना एतस् सूत्रस्य अवशिष्टं यत् भाष्यं तद्विषये विचार्यते। अत्र समाहितम् आसीत् यत्र इर् इति अनुबन्धः भवति तत्र इतोऽनुं धातुः इति सूत्रस्य प्रवृत्तिर्न भवति। तत्र कुम्भिधान्य न्यायेन विज्ञायेत। तद्यथा कुम्भिधानं श्रोत्रियः इत्युच्यते यस्य कुम्भ्यामेव धान्यं स कुम्भिधान्यम्। अतः अत्रापि यत्र इकारः एव इति स इति, यत्र इकारात् अतिरिक्तं किमपि इति भवति सः इति न कथ्यते। अनेन समाहितम्। अत्र ये धातवः सन्ति यत्र इर् इति अनुबन्धः भवति यथा पूर्वम् उक्तम् आसीत् तत्र रेफस्यापि संज्ञा भवति इकारस्यापि संज्ञा भवति। तो रेफस्य अधिकस्य इकारसंज्ञकत्वात् अत्र एतोऽनुं धातु इत्यस्य प्रवृत्तिर्न भविष्यति इति समाहितम्। किन्तु अत्रापि दोषः वर्तते। अतएव भाष्यकारः कथयति नायम् इदिद्विधि कुम्भिधान न्यायेन शक्यो विज्ञातुम्। इदिद्विधिः कुम्भिधान न्यायेन तस्य समाधानं न दातुं शक्यते। अन्यत्र दोषः भविष्यति। इहि दोषः स्यात्। यदा टुनदि समृद्धौ, टुनदि समृद्धौ इत्यत्र टु इत्यस्यापि संज्ञा भवति, इकारस्यापि संज्ञा भवति। इकारातिरिक्तस्य टु इत्यस्यापि संज्ञकत्वात् अत्रापि इतोऽनुं धातुः इति सूत्रस्य प्रवृत्तिः न स्यात्। तेन नन्दति नन्दतः नन्दन्ति ननन्दथुः इत्यादि रूपाणां सिद्धिरेव न स्यात्। अतः कुम्भिधान्य न्यायेन एतस्य समाधानं न कर्तुं शक्यते। अत्र उच्यते भिन्नमपि समाधानं किञ्चित् वर्तते। एवं तर्हि नैवं विज्ञायते इकारस्य इत् अस्य सोऽयम् इति तस्य इदितः इति। इतोऽनुं धातोः इत्यस्य अयम् अर्थः नास्ति यत् इकारः इत् अस्य इति इति। एवं रूपेण तत्र विग्रहः नास्ति। किन्तु किमस्ति, कथं तर्हि इकारः एव इति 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 इदिदन्तस्य अकारः एव इति यत्र इकारः एव इति भवति स एव इदित् इति उच्यते। इदिदन्तस्य अत्र एवं तर्हि नैवं विज्ञायते इकारस्य इत् इति इदित्। इकारः एव इत् इति इदित्। अन्या रीत्या अत्र टुनदि इत्यत्र कथं समाधानं स्यात्। इकारः इत् अस्य इति इदित् इत्युच्यते। तदा
किम समाधानम् अत्र भविष्यति? तो इकारात् रिक्तस्य टु इत्यस्यापि संज्ञा भवति। इकारः एव इति इदित् अत्र एवं स्वीकारे तत्र अत्र इदित् इकार इत संज्ञकः इत्यर्थः एव रूपेण तस्य अर्थः भवति। तेन इकारः एव इदित् इति कर्मधारय समासः। अनया रीत्या तत्र टुनद् इत्यत्रापि इकारस्य इत वर्तते, अतः इदित् वर्तते। चेत् इकारः इत अस्य इत्युच्यते, इकारः एव एवं रूपेण बहुव्रीहि समासः क्रियते। तथा टुनदि समृद्धौ इत्यादि धातुषु अत्र इतोऽनुं धातु इत्यस्य प्रवृत्तिर्न स्यात्, तद्भिन्नस्य टु इत्यस्य इति संज्ञकत्वस्य तत्र सत्त्वात्। किन्तु यदा कर्मधारः क्रियते इकारः एव इति या इकारः इति तत्र इकारस्य इत्थम् अत्र वर्तते टुनदि इत्यत्र, अस्मात् हेतुः इदित्वम् अस्य सिद्ध्यति। एतस्मिन् विषये अन्यदपि समाधानं भाष्यकारः प्रस्तौति। वस्तुतः अत्र इरितो लुम्धातो इत्यत्र नहीं, तत्र इरितो वा इत्यत्र यत्र इर् इति वर्तते सर्वत्र दृश्यते। यथा भिदिर्द्वैधिकरणे भिदिर्विदारणे छिदिर्द्वैधिकरणे इत्यादि धातु यत् इर् इति वर्तते, वस्तुतः तत्र इर् नास्ति, अपि तत्र रि इति वर्तते। भीद्रि छीद्रि इति धातूनां स्वरूपं वर्तते। तत्र ऋकारस्य इत् संज्ञा भवति। इत् संज्ञा अनन्तरं निपातनात् तत्र इत्थं पूर्णप्रः इति रपरत्वे कृते सति भिदिर् छिदिर् दृशिर् एवं रूपेण तेषां स्वरूपं जायते। तर्हि इरुतो वा इत्यस्य किं स्यात्? इरुतो वा इति सूत्रेऽपि तत्र ऋकारः इत् एवं यदा स्वीक्रियते तत्रापि किं भवति? ऋकारः इत् इत्यवस्थायां ऋत इत् धातोः इति सूत्रेण अत्र इत्त्वं स्यात्, प्रपरत्वं स्यात्, तेन इरित् इति रूपं भवति। अत्र प्रश्नः भवति, अत्र यः रि इति वर्तते तस्य तत्र इत्त्वं कथं भवितुमर्हति? यतोहि ऋत इत् धातोः इति यत् सूत्रं वर्तते तस्य यः अर्थः तदनुसारेण सह अंगस्य इत्त्वं करोति। तत्र सूत्रं वर्तते कथयामि तावत् तत्र
एवं तत्र ऋदन्तस्य धातोः अङ्गस्य इति स्यात्। ऋदन्तस्य धातोः अङ्गस्य इति स्यात्। एवं अस्य सूत्रस्य अर्थः वर्तते। अत्र भिद्रि इत्यत्र यः ऋकारः, छिद्रि इत्यत्र यः ऋकारः, तत्र रीत इत् धातु इति सूत्रस्य प्रवृत्ति कथं स्यात्? यद्यपि धातुत्वम् अपि नास्ति, तत्र अंगत्वम् अपि नास्ति, तो धातुत्वं कथं नास्ति, अंगत्वं कथं नास्ति? तर्हि भिदिर्विदारणे छिदिर्द्वैधिकरणे इत्यस्य धातु संज्ञा न भवति। अतः भिद इत्यस्य धातु संज्ञा भवति, छिद इत्यस्य धातु संज्ञा भवति। यतो भ्वादयो धातवः भूवादयो धातवः इति सूत्रस्य प्रवृत्तिवेलायां तत्र अनुबंध विनिर्मुक्तस्यैव धातु संज्ञा इति भाष्यकारेण सिद्धान्तितम्। तस्मात् हेतोः अत्र भिद्रि इत्यवस्थायां छिद्रि इत्यवस्थायां धातुत्वम् अपि नास्ति, अंगसंज्ञा अपि न भवति। यतो हि प्रत्यये परे अंगसंज्ञा भवति, फलतः अत्र अंगत्वम् अपि नास्ति, धातुत्वं नास्ति, कथम् इत्थं स्यात्? एतस्य समाधानं तत्र कैयटः कृतवान्। अनङ्गस्यापि निपातनात् इत्त्वम्, अंगस्यापि निपातनात् इत्त्वम्। अंगस्य इति तत्र उपलक्षणं स्वबोधकत्वे सति स्वेतरबोधकत्वम्। अनङ्गस्यापि अधातुस्यापि, अनङ्गस्यापि अधातुस्यापि भिद्रिघटकस्य रीकारस्य तत्र इत्त्वं भविष्यति। इत्त्वे सति अनन्तरं तत्र निपातनात् इत्त्वे रपरत्वे कृते सति पूर्वम् इत्संज्ञायाम् अनन्तरम् इत्त्वं रपरत्वं भिदिर् छिदिर् इति भवति अनया रीत्या। अत्र उक्तं वर्तते यत् तत्र च भिद्री शब्दे पूर्वं रीकारस्य इत्संज्ञा ततः इत्त्वे रपरत्वे। इत्संज्ञायां जातां यदा इत्त्वं रपरत्वं भवति तर्हि तत्रापि स्थानविद्भावात् इत्त्वम् आयाति, इत्संज्ञात्वम् आयाति। इत्संज्ञात्वस्य धर्मस्य तत्र सत्त्वात् तस्य लोप इति सूत्रेण तस्य लोपः भवति। यतः भिद् इत्येव तिष्ठति, छिद् इत्येव तिष्ठति। किन्तु उपदेशवेलायां तत्र भिद्री छिद्री इत्यादिषु पूर्वम् इत्संज्ञायां जातायाम् अनन्तरम् इत्त्वे रपरत्वे च कृते भिदिर् छिदिर् इति धातोः स्वरूपं भवति। फलतः तत्र इदित्वम् अस्त्येव न हृदित्वम् एव वर्तते इति कृत्वा अत्र इतो निधातु इत्यस्य प्रवृत्तिर्न भविष्यति इति समाधानम् उक्तं वर्तते। इरितो वा इत्यत्रापि रि इत् इति सूत्रं वर्तते। रि इतः अत्रापि रि घटकस्य रि इत्यत्र निपातनात् रीत इत् धातु इत्यनेन इत्त्वे रपरत्वे कृते तर्हि हृदित् इति भवति। एवं तत्रापि समाधानं कृतं वर्तते। इरितो वा इति भवति। एतद्विषये एतत् समाधानं कथंचित् मत्वा भाष्यकारः अपरमपि समाधानं प्रस्तौति। अथवा आचार्य प्रवृत्तिर्ज्ञापयति नैवं जातीयकानाम् इदिद् विधिर्भवति। अर्थात यत्र छिदिर्द्वैधीकरणे विधिर्विदारणे इत्यादिषु धातुषु यत्र इर् इत्यनुबन्धः वर्तते, इर् इति अनुबन्ध संयुक्तेषु धातुषु तत्र इद् विधिर्न भवति इति विज्ञायते। आचार्य प्रवृत्ति तथा ज्ञापयति। यदयम् इरितः कांश्चित् नुमनुशक्तान् पठति। कारणं किमस्ति? यदा घटकस्य इकारस्य इत्त्वे सति इतो नुम् धातोः इति सूत्रस्य प्रवृत्तिर्भवति चेत् तर्हि उ बुन्दिर् निशामने
स्कन्दिर्गतिशोषणयोः अनयोः धातयोः तत्र नकार विशिष्टम उपदेशः कथं वर्तते। नकार विशिष्टः यः उपदेशः उबुन्दिर् अत्र नुम् अपि वर्तते, इर् इत्यपि वर्तते। स्कन्दिर् अत्रापि नुम् इत्यपि वर्तते, इर् इत्यपि वर्तते। तो अत्र इर् घटकस्य इकारस्य इत्वस्य सत्वात् इतुनु धातु इति सूत्रे स्वतः एव नुम् स्यात्। नुम् विशिष्टस्य धातोः उपदेशस्य किं प्रयोजनम् इति प्रश्नः भवति। एतस्य प्रश्नस्य सत्वात् अत्र एवं भूतः उपदेशः व्यर्थीभूय कल्पयति ज्ञापयति यत् यत्र इर् इत्यनुबन्धे इद् विधिर्न प्रवर्तते, अर्थात् इतो नुम् धातुः इत्यादि सूत्राणां तत्र प्रवृत्तिर्न भवति इत्यर्थः। यदा न भवति तदा नुमागमः स्यात्, अतएव नुम् विशिष्टम् विशिष्टः उपदेशः एवं भूतानां धातूनां विहितं वर्तते, विहितः वर्तते। एवं तत्र समाधानं वर्तते। अन्यत् समाधानमपि भवति। अथवा आचार्यप्रवृत्तिर्ज्ञापयति इर् शब्दस्य इति संज्ञा भवति यत् यदायम् इर्तो वा इत्याह। अत्र इर् इति समुदायस्य इति संज्ञा भवति। इति समुदायस्य इति संज्ञा भवति नाम रेफस्य इति संज्ञा भवति हलन्तिनि सूत्रेण इकारस्य उद्देश्य नासीत् सूत्रेण एवं रूपं तत्र स्वरूपं वर्तते। फलतः अत्र केवलम् इदित्वं नास्ति, अतः अत्र दोषः न भवितुमर्हति। अन्यत् समाधानं तत्र वर्तते, अन्तिमं समाधानम् अथवान्त इति वर्तते। एकं सूत्रं वर्तते गोः पादान्ते। गोः पादान्ते इत्यस्य सूत्रस्य अनन्तरमेव इतो नुम् धातुः इति सूत्रं वर्तते। तो अस्मात् गोः पादान्ते इति धातोः अन्त इति शब्दस्य तत्र अनुवृत्तिर्भवति। अन्तः इकारः इति यस्य एवं भूतः अन्तेदित् यः धातुः तत्रैव नुमागमो भवति, अन्यत्र न भवति। छिदिर्द्वैधिकरणे हिदिर्विदारणे इत्यादिषु धातुषु अन्त्ये रेफः वर्तते, न तु इकारः। फलतः अत्र इतो नुम् धातु इति सूत्रस्य प्रवृत्तिर्नैव न स्यात्। अतः अत्र न कश्चन दोषः एवं रूपेण समाहितः। अनेन आयातं यत् अथवा आचार्यप्रवृत्तिर्ज्ञा नई जातीकानाम् इदित् भवति यदम् इरितः कांश्चिन् नुम् अनुषक्तान् पठति उबुन्दिर्निशामने स्कन्दिर्गतिशोषणयोः एतत् यत् समाधानं वर्तते। अथवा आचार्यप्रवृत्तिर्ज्ञाप्यति इति शब्दस्य इति संज्ञा भवति यदयम् इरुतो वा इत्याह इत्यादि। एतत् समाधानं तत्र सुष्ठु प्रतीयते इति वक्तुं शक्यते। इत्थं चुटु इति सूत्रस्य व्याख्यानं सञ्जातम्। अधुना तस्य लोपः इति सूत्रस्य विषये भाष्यकारस्य चिन्तनं तत् भवतां सम्मुखे उपस्थाप्यते। तस्य लोपः इति सूत्रं सर्वैः पठितं वर्तते। तस्य इति संज्ञकस्य लोपः स्यात् इति सूत्राणि। अत्र तस्य इति सूत्रस्य तस्य लोपः इति सूत्रे तस्य ग्रहणस्य किं प्रयोजनम् इति पूर्वं प्रश्नः भवति भाष्यकारेदृशः। यतो हि लोप पदार्थः कः अभावः स च भावोपाधिः एव प्रतीयते। अन्यथा तत्र प्रकरणात् इति संज्ञयैव लोपः भविष्यति। यतो हि इत्यस्य इति पदस्य एति गच्छति इति इत् अर्थात् यस्य लोपः भवति स इत् भवति। एवं रीत्या संज्ञयैव तस्य
लोपः भविष्यति अत्र तस्य ग्रहणस्य का आवश्यकता इति प्रश्नः भवति। एतस्य समाधानम् अत्र दत्तम्। इत संज्ञकः प्रतिनिर्दिश्यते यतो हि तस्य लोपः इति रीत्या तस्य इति सर्वनामपदम् सर्वनामपदं प्रकृतस्य ग्राहकं भवति, बुद्धिस्थस्य ग्राहकं भवति। ते बुद्धिस्थः कः वर्तते अत्र इत प्रकरणे इत इत्येव वर्तते। अतः तस्य इत संज्ञकस्य लोपः स्यात् इत्यर्थः निष्पद्यते। तस्य इति पदेन बुद्धिस्थस्य इत पदार्थस्य तत्र ग्रहणात् इति तात्पर्यम्। तस्य विषये चिन्त्यते इत संज्ञकः प्रतिनिर्दिश्यते तस्य इति ग्रहणेन इति यत् कथनं वर्तते तन्न समीचीनं। नैतत् अस्ति प्रयोजनं प्रकृतम् इति वर्तते क्व प्रकृतम् उपदेशजनासिक इति। अर्थात् तस्य लोपः इत्यत्र तस्य ग्रहणस्य आवश्यकता नास्ति। उपदेशजनासिक इति सूत्रेण इति वर्तते, तो लोपः इत्येव सूत्रमस्तु। कस्य लोपः इति जिज्ञासायां प्रकरणात् इति तत्र अनुवर्तते। इतः लोपः भवति। इतः लोपः भवति नाम इत्संज्ञकस्य लोपः भवति इत्यर्थः स्वयमेव स्यात्। अतः अत्र तस्य ग्रहणस्य आवश्यकता नास्ति इति तत्र प्रश्नस्य आक्षेपस्य विषये उक्तं वर्तते। तस्मिन् विषये पुनः चिन्त्यते तद्वै प्रथमान्विष्टं षष्ठी निर्दिष्टेन च इहात्। अर्थात अत्र लोपः इति पदं वर्तते। अत्र एतस्य तत्र यः अत्र यस्य सम्बन्धः भवितुमर्हेत् तस्यैव अत्र ग्रहणं स्यात्। चेत् प्रथमान्तस्य इत् पदार्थस्य अत्र अनुवृत्तिः स्यात् तदा अत्र इद् रूप लोपः इति सूत्रस्वरूपं स्यात्। अतः षष्ठ्यन्तम् षष्ठ्यन्तस्य इत् पदस्य अत्र ग्रहणं करणीयं। तत्तु नास्ति, फलतः तस्य इति ग्रहणम् आवश्यकं भवति। भाष्यकारः कथयति अर्थात् विभक्ति परिणामो भविष्यति। अर्थात् येन यस्य सम्बन्धः तत्र यस्य येन सम्बन्धः तस्य तत्र षष्ठी भवति। अत्र इतः लोप शब्देन सम्बन्धः, अतः अनुवृत्तस्य इत पदार्थस्य अत्र अर्थात् सम्बन्धस्य सत्वात् अत्र षष्ठी स्यात्। अतः इतः लोपः इत्येव सूत्रार्थस्य स्वरूपं सिद्ध्यति। एवं तत्र लोकेऽपि दृश्यते। यथा उच्चानि देवदत्तस्य गृहाणि आमन्त्रयस्व देवदत्तम्। तो आमन्त्रयस्व एनम् इत्युक्ते देवदत्तम्। अत्र उच्चानि देवदत्तस्य गृहाणि इति वाक्ये देवदत्तस्य इति यत् पदं तत् षष्ठ्यन्तं पदं वर्तते। किन्तु आमन्त्रयस्व एनम् यदा उच्यते तर्हि एनम् इति पदेन देवदत्तं द्वितीयान्तं पदं विधाय अर्थतः अत्र अनुकृष्यते। तेन आमन्त्रयस्व देवदत्तम् इत्यर्थः गम्यते। एवैव देवदत्तस्य गावः अश्व हिरण्यं च। अनया रीत्या अत्र देवदत्तस्य इति पदं षष्ठ्यन्तं तिष्ठति। किन्तु आढ्यो वैधेयः देवदत्तः। अत्र आढ्यः वैधेयः इत्युक्ते तत्र प्रथमान्तः देवदत्त शब्दः अनुकृष्यते। अनया रीत्या ज्ञायते यत् अर्थात् विभक्ति परिणामो भवति। उपदेशजनासिक इत्यत्र उपदिष्टः इत् शब्दः तत्र प्रथमान्तः भवति। किन्तु यदा तस्य लोपः इति सूत्रे तस्य अनुवर्तनं क्रियते तदा तत्र षष्ठ्यन्तत्वेन तस्य विपरिणामः भवति। इतः लोपः इत्येव सूत्रस्वरूपं स्यात्।
एवं रीत्या एतस्य व्याख्यानं विहितम्। पुरस्सा षष्ठी निर्दिष्टं सदर्थात् द्वितीया निर्दिष्टं प्रथमादिष्टं च भवति। पूर्वं यत् पदं षष्ठी निर्दिष्टं वर्तते सदर्थात् अर्थात् तस्य आवश्यकस्य अर्थस्य तत्र आवश्यकत्वात् द्वितीया निर्दिष्टं भवति प्रथमानिर्दिष्टं च भवति। यथा तत्र उदाहरणे दत्तं वैधेयात् आढ्यो देव वैधेयः इत्यत्र प्रथमान्तः देवदत्तः शब्दः गृह्यते। अन्यत्र आमन्त्रयस्व एनम् इत्यत्र देवदत्तम् इति द्वितीयान्तं पदं ज्ञायते। एवं रीत्या तत्र वक्तुं शक्यते। एवं यहापि पुरस्तात् प्रथमानिर्दिष्टं यत् पदं सदर्थात् षष्ठीनिर्दिष्टम् अत्र तस्लोपैसूत्रे भवति। अतः विभक्ति विपरिणामे तत्र न किंचित् बाधक न कश्चन बाधकः वर्तते। तो सादृश्यात् तत्त्वाध्यवसायात् विपरिणामः भवति विभक्तीनां। वाक्यांतरे तु योग विभक्त्यन्तं परमार्थतः शब्दान्तरमेव सन्निधीयते। यादृशी योग्यता आवश्यकी भवति पदस्य तादृशमेव तस्य स्वरूपं निर्धार्यते। अनुवृत्तस्य तेन यत्र प्रथमान्तत्वेन दृष्टा स एव यत्र अनुवर्तते यस्य विभक्तस्य स्वरूपस्य आवश्यकता भवति तद्रूपमेव तत् उपतिष्ठते तात्पर्यम्। एवं तर्हि प्रयोजनं ये अनेकाल इद संज्ञास्तेषां लोपः सर्वादेशो यथा स्यात् एतत् समाधानं भवति। ये अनेकाल इद संज्ञा येषाम् इद संज्ञा भवति किन्तु ते अनेकाल वर्तन्ते तेषां लोपः सर्वादेशो यथा स्यात् तेषां लोपः स्यात् सर्वादेशः स्यात् एतदर्थम् अत्र आवश्यकं वर्तते। अथ क्रियमाणेऽपि वै तस्य ग्रहणे कथं मीव लोपः सर्वादेशो लभ्यः भवतु नाम अत्र तस्य लोपः इति सूत्रे तस्य ग्रहणं क्रियते किन्तु सर्वादेशः लोपः कथं लभ्यः स्यात् तस्य विषये किं चिन्तनं वर्तते। भाष्यकारः कथयति लभ्यः इत्यर्थः कुतः वचनप्रामाण्यम्। अतस्य इत्यत् वचनं वर्तते वचनप्रामाण्यात् तस्य ग्रहणसामर्थ्यात् समुदायस्यापि लोपः भवितुमर्हति। यस्य इति संज्ञा भवति सकस्यापि तस्य लोपः भवति सः एको वा भवेत् समुदायो वा भवेत्। अत्र समुदायस्य लोपः सर्वादेशः लभ्यः इति प्रश्नः एव कथं सञ्जातः। यतोहि दृशिर्प्रेक्षणे विधिर्विदारणे छिदिर्द्वैधिकरणे इत्यादिषु धातुषु यत् तिर वर्तते तत्र रेफस्य इति संज्ञा भवति हलन्तमित्यनेन इकारस्य इति संज्ञा भवति उद्देश्यनासिक सूत्रेण। अनयोः तत्र समुदायः भवति इति संज्ञकयोः। फलतः यत्र समुदायस्तस्य लोपः इति सूत्रेण लोपः कथं स्यात् इति प्रश्नः। अर्थात् लोपः सर्वादेशः लोपः अपि आदेशः कर्तव्यः स आदेशः अभावरूपः आदेशः। अतः अत्र सर्वादेशः लोपः सर्वादेशः कथं स्यात् इति प्रश्नः जातः। अत्र उच्यते लभ्यम् इत्यादि कथनं वचनं प्रामाण्यात् तस्य लोपः इति वचनं वर्तते तत् प्रामाण्यति भवति। तस्य ग्रहण सामर्थ्यात् तस्य ग्रहणं तो तस्य इति संज्ञा कस्य एका इति संज्ञा का भवतु द्वौ वा भवेत् भवतः त्रयो वा भवन्तु एको वा भवतु द्वौ वा भवतां त्रयो वा भवन्तु सर्वत्र एतस्य प्रवृत्तिर्भवति तस्य लोपः इति सूत्रस्य तात्पर्यम्। अग्रे तत्र अपरः विचारः पतति। इतो लोपे अणलत्वा निष्ठा सूपसंख्यानमित् प्रतिषेधा इति वार्तिकं वर्तते। एतस्य किं तात्पर्यम्? इतो लोपे णल अथवा निष्ठा सूपसंख्यानं कर्तव्यम्। अत्र अणलिति णकारस्य
लकारस्य च लोपः भवति। त्वा इत्यत्र केवलं ककारस्य लोपः भवति। निष्ठाक्ता तवत् इत्यत्र ककारस्य तवत् इति ककारस्य उकारस्य इति संज्ञा भवति। तत्र कः दोषः आपतति इति विषये उच्यते। इतो लोपे अणलत्वा निष्ठासु उपसंख्यानम् इत प्रति उपसंख्यानं करणीयम्। किम् उपसंख्यानं करणीयम्? किं वा करणीयम्? अत्र उच्यते। अत्र अडल इति कृते पपाच इति रूपं भवति। णकारस्य संज्ञायां जातायां तत्र अतुधा इति वृद्धौ सत्यां तत्र अहं पपाच इति रूपं भवति। णलुत्तमो वा इति विकल्पेषणित विधानात् अहं पपाच अहं पपच इति रूपत्वेन जायते। अथवा इत्यत्रापि तथैव वर्तते। देवित्वा सेवित्वा इति भवति रागमे सति। अत्र गुणः कथं स्यात्? अत्र णित्वात् अत्र पपाच इत्यत्र वृद्धिर्भवति। त्वा इत्यत्र कित्वात् अत्र कित्वनिषेधात् गुणः भवति। शयितः शयितवान् अत्रापि कित् वर्तते। अत्रापि तथैव गुणः भवति। कथं गुणः स्यात्? शयितः शयितवान् इत्यत्र गुणस्य निषेध अत्र निषेधः कथं न भवति? अत्र उच्यते किं पुनः कारणं न सिद्ध्यति। प्रश्नः भवति यत् पपच देवित्वा सेवित्वा शयिता शयितवान् इत्यादि प्रयोगाणां सिद्धि कथं न भवतुमर्हति? उच्यते इत प्रतिषेधात्। इतः प्रतिषेधः भवति। कथम् इत प्रतिषेधः भवति? प्रतिषिध्यते तत्र इति संज्ञा। णलुत्वो वा णिद् भवति णिद् वा भवति। णलुत्वमा इति सूत्रेण अत्र अहं पपच इत्यत्र णिद्वद्भावः विकल्पेन भवति। एकदा भवति एकदा न भवति। अर्थात् एकस्य णकारस्य इति संज्ञा प्रतिषेधः भवति। यदा प्रतिषेधः भवति तत्र णित्वं न भवति। णित्वाभावात् अत्र अदुधा इत्यनेन सूत्रेण वृद्धिः न स्यात्। अक्त्वा सेट् किद् भवति? अत्र अक्त्वा सेट् अत्र किद् न भवति। कित्तस्य तस्य निषेधः भवति। अक्त्वा सेट् इति सूत्रं वर्तते। अक्त्वा सेट् अक्त्वा किद् न भवति इति निषेधः प्रवर्तते। तेन देवित्वा सेवित्वा भवति। निष्ठा सेट् इण न भवति। अतः अत्रापि निषेधः। एवमेव तत्र शयिता शयितवान् अत्रापि कित्वं निषिध्यते। फलतः एतेषु अस्त्रेषु दोषः भवति। उच्यते सिद्धंतो डलादीनां ग्रहण प्रतिषेधात्। अत्र उच्यते सिद्धमेतत् अर्थात् एतत् सिद्धमस्ति। कथं सिद्धं वर्तते? डलादीनां ग्रहणानि प्रतिषिध्यन्ते। डलादीनां ग्रहणानि यत्र डलादीनां ग्रहणं वर्तते तेषां प्रतिषेधः भवति। यथा णलुत्वमवा इति णिद्ग्रहणेन गृह्यते। णलुत्वमवा इति णिद्ग्रहणेन गृह्यते। अर्थात् एकदा तत्र णित्वं भवति एकदा तत्र न भवति। यदा णिद्ग्रहणं भवति तदा णिद्ग्रहणात् तत्र दीर्घः भवति। तेन अहं पपाच इत्यपि रूपं सिद्ध्यति। ये विकल्पेन तस्य प्रवृत्तेः सत्त्वात् अत्र एकदा पपाच एकदा पपच इति रूपं जायते। अक्त्वा सेड् न किद् ग्रहणेन गृह्यते। अत्र नित्यम् अक्त्वा सेड् किद् ग्रहणेन गृह्यते इति कृत्वा किद् ग्रहणेन गृह्यते। अस्मात् हेतोः तत्र देवित्वा सेवित्वा इति रूपं सदैव स्यात्। दिवित्वा सीवित्वा इति रूपं न कथं भवतुमर्हति। निष्ठा सेट् न किद् ग्रहणेन गृह्यते। एवं भूत निष्ठा संज्ञकौ यौ प्रत्ययौ भवता तत्तवतु इति तत्र सेट् तवतु तत्रापि किद्वद्भावः न भवति। तेन शयितः शयितवान् इत्यत्र कश्चन दोषः न जायते। एवं रूपेण समाहितम्। अन्यत् समाधानम् अत्र दीयते। निर्दिष्टलोपाद्वा सिद्धमेव
अथवा निर्दिष्टस्य अयम लोपः क्रियते तस्मात् सिद्धं निर्दिष्टस्य अर्थात इत्संज्ञकत्वेन यह निर्दिष्टः तस्य लोपः भवति अनेन सूत्रेण अतः तत्र दोषः नास्ति। अत्रोच्यते अग्रे तत्र तुष्मानां प्रतिषेधः। तुष्मानां अर्थात न विभक्तो तुष्माः इति तुष्म इति शब्देन तकार सवर मकाराणां तत्र इत्संज्ञया प्रतिषेधो वक्तव्यः। तत्र तुष्मानां प्रतिषेधो वक्तव्यः। तस्मात् तस्मिन् यस्मात् यस्मिन् वृक्षाः प्लक्षाः अचिनवम् असुनवम् अकर्मम् इत्युदाहरणानि तत्र दत्तानि। तो तस्मात् तस्मिन् इत्यत्र वर्गः वर्तते। यस्मिन् यस्मात् यस्मिन् इत्यत्रापि वर्गः वर्तते। वृक्षाः प्लक्षाः इत्यत्र सकारः वर्तते। अचिनवम् असुनवम् अकर्मम् इत्यत्र मकारः वर्तते। एतेषाम् इत्संज्ञा निषेधाय अत्र न विभक्तो तुष्मा इति सूत्रे तुष्मा इत्यस्य ग्रहणं वर्तते इति तत्र प्रश्नः वर्तते। एतस्य उत्तरं वदति न वा उच्चारण सामर्थ्यात् अर्थात् अत्र दोषः न भवति न वा वक्तव्यः। किं कारणम्? उच्चारण सामर्थ्यात् अत्र लोपः न भविष्यति। यतो हि अत्र तस्मात् इति या टाङ्गस्य स्वामिनाथस्याः इत्यत्र आतिथि ग्रहणं कृतं वर्तते। एवमेव गसिगो स्मात् स्मिनौ इत्यत्र स्मिन् स्मात् इति ग्रहणं यद् वर्तते। एवमेव वृक्षाः प्लक्षाः इत्यत्र जस् इत्यत्र सकारः यः वर्तते तत्र तादृश उपदेश सामर्थ्यात् अत्र इत्संज्ञानं भविष्यति। एवमेव अचिनवम् असुनवम् अकर्मम् इत्यत्रापि अम् इति आदेशः भवति मिपः स्थाने। तत्र एवं तत्र अम् समाद्धेतुः अत्रापि न कश्चन दोषः। तो एवं न वा उच्चारण सामर्थ्यात् अत्र उच्चारण सामर्थ्यात् तत्र लोपः न भविष्यति। पुनः अत्र प्रश्नः भवति अनुबन्धलोपे भावाभावयोः विप्रतिषेधात् प्रसिद्धिः। अनुबन्धलोपे भावाभावयोर्विरोधात् अप्रसिद्धिः। भावस्य अभावस्य उभयोः विरोधात् अत्र प्रसिद्धिः स्यात् अनुबन्धलोपः स्यात्। न ज्ञायते केन अभिप्रायेण प्रसजति केन निवृत्तिं करोति अर्थात केन अभिप्रायेण तस्य अनुबन्धस्य तत्र प्रसक्तता भवति केन प्रयोजनेन पुनः तस्य निवृत्तिः क्रियते। यदा निवृत्तिः एव करणीया तर्हि तत्र तस्य तेषां प्रसजनमपि न स्यात् इति विषये अत्र भगवता भाष्यकारेण उक्तम्। तस्य तात्पर्यं प्रदीपकारः कथयति यथा कश्चित् वक्ति घटोऽस्ति पुनश्च वक्ति नास्ति तथा अनुबन्धानाम् उच्चारणात् भावानुज्ञानं लोप विधानाच्च अभावानुज्ञानम् इति विरोधात् अप्रामाण्य प्रसंगः अस्ति वा नास्ति वा इति तस्य ज्ञानं कथं स्यात्। अत्र उच्यते अत्र न कश्चन दोषः। सिद्धं तु अपवादन्यायेन यथा अबाधत्वात् प्रवाद उत्सर्ग शास्त्र से प्रवृत्तिर्न भवति तथैव निषेध शास्त्रेण तस्य निषेधात् विधिसूत्रस्य तत्र प्रवृत्तिर्न भवति इत्येव तात्पर्यं तस्य वर्तते। सिद्धमेतत् कथम् अपवादन्यायेन किं पुनः तथा यथा उत्सर्गापवादौ यथा उत्सर्गं प्रवाद्य अपवादः प्रवर्तते तथैव अत्रापि बोध्यम्। भावो हि कार्यार्थो अनन्यार्थो लोपः भावनां कार्यं करिष्यामि इति अनुबन्धः आसज्यते कार्यात् अन्यत् मा भूत् इति लोपः। एवं अत्रापि तथा वर्तते। यदा कार्यं वर्तते तदा अनुबन्ध विषये तत्र चिन्तितम्। अनन्तरं यदा कार्यं सञ्जातं तदा अत्र किम् उच्यते कार्यं करिष्यामि इत्यनुबन्धः आसज्यते
कार्यात् अन्यत मा भूत्, कार्यात् व्यतिरिक्त स्थले एतस्य प्रवृत्तिर्न स्यात् अस्मात् हेतोः तस्य लोपः भवति इति एतस्य तात्पर्यम्। अग्रे उच्यते अथ यस्य अनुबन्धः सज्जते किं स तस्य एकान्तो भूत् आहिषित अनेकान्तः। अत्र अयं पक्षः विशेषरूपेण विचारितः वर्तते यत् अनुबन्धः एकान्तो भवति अनेकान्तो भवति। एतस्मिन् विषये भूयान् विचारः नागेशभट्टेन परिभाषेन्दुशेखरे विहितः। स एव विषयः अत्र उपस्थाप्यते भगवता भाष्यकारेण, अथवा भाष्ये यादृशः विचारः अत्र समागतः तादृशं तत्र प्रदर्शनं कृतं वर्तते इति बोध्यते। अत्र अतएव अत्र विचारः अर्थात अनुबंध विषये अनुबंध लोप विषये यत्र विचारः संजातः, अर्थात यत्र अनुबन्धानां कार्यं वर्तते तत्रैव अनुबन्धाः भवन्ति, तत्रैव इत्संज्ञादि कार्यं जायते, इत्संज्ञकत्वम् अनुबन्धत्वम् इत्यस्य स्वरूपमस्ति। यत्र तेषां कार्यं नास्ति तत्र तेषां प्रवृत्तिर्न भवेत् इति कृत्वा तेषां लोपः क्रियते। केवलम् इत्संज्ञायां जातायां लोपः न प्रवर्तते इति तात्पर्यम्। अतएव अयं प्रवृत्तीनाम् अन्तेन कारस्य इत्संज्ञकत्वात् तस्य इत्संज्ञाय तस्याः इत्संज्ञायाः मुख्यं प्रयोजनं वर्तते प्रत्याहारसिद्धिः। प्रत्याहारसिद्ध्यनन्तरं तत्कार्यं विरमति। किन्तु यत्र प्रवृत्तिः भवति तत्र नकारस्य ककारस्य एवं भूतानाम् अनुबन्धानाम् अन्यत्र प्रवृत्तिर्न भवति। अतएव उक्तं वर्तते प्रत्याहारेषु तां न ग्रहणम् इति। यतो हि तत्र प्रवृत्तिवेलायां तेषां लोपः भवति एकान्तत्वात्। एवं तादृशः विचारः तत्र संजातः। अधुना उच्यते अनुबन्धाः ये सन्ति ते एकान्ताः वा आहुषित अनेकान्तः। एकान्त इत्यस्य एकः अन्तः देशः, अन्तः अर्थात् देशः, एकः देशः यस्य इति देशः नाम अवयवः। एकः देशः इति एकान्तः। देश शब्दः तस्य अवयवार्थः वर्तते। एकान्त इति शब्दस्य अवयवः। एकः देशः अत्र अवयवः भवति। यतो हि अन्त इति पदार्थः कः? अन्त्यावयवः। तस्य एकादेशः कः भवति? अन्तः अवयवः इति। अतएव अत्र एकान्त शब्दस्य एकावयवः इति अर्थः भवति। पुनः शृण्वन्तु। एकान्त इत्यत्र एकः, अन्ता नाम अन्त्यावयवः। यतो हि अन्त शब्दः अवयववाची वर्तते, अन्त्यावयवः। तत्र तस्य एकदेशः कः? अन्तः। तत्र अवयवः भवति। अतएव एकान्त इत्यस्य अवयवः इति अर्थः भवति। एवं अत्र समाहितम् एकादेशः अवयवः इत्यर्थः। अनेकान्तः तु उपलक्षणम् एव केवलं यथा काकस्य गृहस्य काकः तत्रोपलभ्यमानस्य रूपद्वय दर्शनात् वृक्षे शाखा बलाकयोरिति प्रश्नः। अत्र प्रदीपकारः इत्थं तत्र व्याख्यातवान् एकान्त शब्दस्य अर्थः। अनेकान्तः अत्र केवलं उपलक्षण रूपेण भवति। यथा काकवन्तो देवदत्तस्य गृहाः इत्युक्ते यस्मिन् गृहे काकगृहयोः सम्बन्धः दृष्टः आधाराधेयभावरूपः, तेन सम्बन्धेन तं गृहं सः जानाति, अनन्तरं तं गृहं जानाति। अत्र उपलक्षणं नाम अविद्यमानत्वे सति इतर व्यावर्तकत्वम् उपलक्षणत्वम्। उपलक्षणं तत्र द्विविधम्।
विशेषण रूपम एवं च तत्र लक्षण रूपम। यदा सुवेदकत्वे सति स्वेतरबोधकत्वम् इति उपलक्षण रूपम वर्तते। उपलक्षण लक्षणस्य समीपम उपलक्षण। अत्र विशेषण रूपम वर्तते। यतो विशेषणं किं विद्यमानत्वे सति द्रव्यावर्तकत्वम्। अत्र अविद्यमानत्वे सति इतर व्यावर्तकत्वं वर्तते। यदा यतो हि ग्रह समीप समये तत्र तस्मिन् ग्रहे काकः न सन्ति, तथापि पूर्वं काकसम्बन्धी युक् तद्भवनम् आसीत् इति कृत्वा तस्य भवनस्य ज्ञानं भवति। अविद्यमानोऽपि काकः तं गृहं तत्र बोधयति। एवं रूपेण तस्य स्वरूपं तत्र संजातम्। एकान्तः तत्रोपलब्धेः। एकान्त इत्याह। कुतः तत्रोपलब्धेः? तत्र नाम यस्मिन् तत्र अनुबन्धः वर्तते, तो तत्र सः अनुबन्धः दृश्यते। अवयवत्वेन तत्र दृष्टः वर्तते। यथा गुणो कुक्टुक् शरि इत्यत्र कुक्टुक् इत्यत्र उकारः ककारः अनुबन्धः दृश्यते। तत्र एकान्तः तत्रोपलब्धेः। सः एकान्तः। एकान्तः नाम तत्र अवयवः भवति स्वबोध्यस्य स्वबोधकस्य। एकान्त इत्याह। कुतः तत्रोपलब्धेः। तत्रस्थः हि असौ उपलभ्यते। यथा वृक्षस्य शाखाः वृक्षैकान्तोपलभ्यते। यत् वृक्षशाखा वृक्षे दृश्यन्ते, तथैव अनुबन्धाः स्वबोधके शब्दे दृश्यन्ते। यथा अस्माभिः उक्तं तत्र गुणो कुक्टुक् शरेत् कुक्टुक् इतोऽनुम् धातु इत्यत्र नुम् इति स्वरूपस्य मकारस्य उकारस्य। एवमेव भिदिर् विदारणे छिदिर् द्वैधिकरणे अत्र उपदेशस्य धातोः छिदिर् धातोः भिदिर् इति धातोः तत्र इर् इत्यस्य अनुबन्धस्य तत्र ग्रहणं भवति। अनेन ज्ञायते यत् अनुबन्धाः अनेकान्तः एकान्तः अयमेव पक्षः तत्र वर्तते। यतो हि यत्र पृथक्तया पूर्णः विचारः करणीयः, तत्र अतएव अत्रैव विरम्यते। श्वः इत्यस्मिन् विषये पुनः सम्यक् विचारः भविष्यति। अधुना अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।